अथ 4अधिकशततमः सर्गः। वसिष्ठः पुरतः कृत्वा दारान् दशरथस्य च अभिचक्राम तम् देशम् रामदर्शनतर्षितः। राजपत्न्यश्च गच्छन्त्यो मन्दम् मन्दाकिनीम् प्रति तदृशस्तत्र तत्तीर्थम् रामलक्ष्मणसेवितम्। कौसल्या बाष्पपूर्णेन मुखेन परिशुष्यता सुमित्रामब्रवीद्दीनाम् याश्चान्या राजयोषितः। इदम् तेषामनाथानाम् क्लिष्टमक्लिष्टकर्मणाम् वने प्राक्कलनम् तीर्थम् ये ते निर्विषयीकृताः। इतः सुमित्रे पुत्रस्ते सदा जलमतन्द्रितः स्वयम् हरति सौमित्रिर्मम पुत्रस्य कारणात्। जघन्यमपि ते पुत्रः कृतवान्न तु गर्हितः भ्रातुर्यदर्थरहितम् सर्वम् तद्गर्हितम् गुणैः। अद्यायमपि ते पुत्रः क्लेशानाम तथोचितः नीचानर्थसमाचारम् सज्जम् कर्म प्रमुञ्चतु। दक्षिणाग्रेषु दर्भेषु साददर्श महीतले पितुरिङ्गुदिपिण्याकम् न्यस्तमायतलोचना। तम् भूमौ पितुरार्तेन न्यस्तम् रामेण वीक्ष्य सा उवाच देवी कौसल्या सर्वा दशरथस्त्रियः इदमिक्ष्वाकुनाथस्य राघवस्य महात्मनः। राघवेण पितुर्दत्तम् पश्यतैतद्यथाविधि तस्य देवसमानस्य पार्थिवस्य महात्मनः। नैतदौपयिकम् मन्ये भुक्तभोगस्य भोजनम् चतुरन्ताम् महीम् भुक्त्वा महेन्द्रसदृशो भुवि कथमिङ्गुदिपिण्याकम् स भुङ्क्ते वसुधाधिपः। अतो दुःखतरम् लोके न किञ्चित् प्रतिभाति मे यत्र रामः पितुर्दद्यादिङ्गुदीक्षोदमृद्धिमान्। रामेणेङ्गुदिपिण्याकम् पितुर्दत्तम् समीक्ष्य मे कथम् दुःखेन हृदयम् न स्फोटति सहस्रधा। श्रुतिस्तु खल्वियम् सत्या लौकिकी प्रतिभाति मे यदन्नः पुरुषो भवति तदन्नास्तस्य देवताः। एवमार्ताम् सपत्न्यस्ता जग्मुराश्वास्यताम् तदा ददृशश्चाश्रमे रामम् स्वर्गच्युतमिवामरम्। तम् भोगैः सम्परित्यक्तम् रामम् सम्प्रेक्ष्य मातरः आर्तामुमुचुरश्रूणि सस्वरम् शोककर्षिताः। तासाम् रामः समुत्थाय जग्राह चरणाम्बुजान्। मातॄणाम् मनुजव्याघ्रः सर्वासाम् सत्यसङ्गरः ताः पाणिभिः सुखस्पर्शैर्मृद्वङ्गुलितलैः शुभैः प्रममार्जूरजः पृष्ठाद्रामस्यायतलोचनाः। सौमित्रिरपि ताः सर्वा मातॄः सम्प्रेक्ष्य दुःखितः अभ्यवादयदासक्तम् शनैरामादनन्तरम्। यथा रामे तथा तस्मिन् सर्वाववृतिरे स्त्रियः वृत्तिम् दशरथाज्जाते लक्ष्मणे शुभलक्षणे। सीतापि चरणांस्तासामुपसङ्गृह्य दुःखिता श्वश्रूणामश्रुपूर्णाक्षी सम्बभूवाग्रतस्थिता। ताम् परिष्वज्य दुःखार्ता माता दुहितरम् यथा वनवासकृतान् दीनाम् कौसल्या वाक्यमब्रवीत्। वैदेहराजन्यसुता स्नुषा दशरथस्य च रामपत्नी कथम् दुःखम् सम्प्राप्ता विजने वने। पद्ममातपसन्तप्तम् परिक्लिष्टमिवोत्पलम् काञ्चनम् रजसाध्वस्तम् क्लिष्टम् चन्द्रमिवाम्बुदैः। मुखम् ते प्रेक्ष्य माम् शोको दहत्यग्निरिवाश्रयम्। भृशम् मनसि वैदेहि व्यसनारणिसम्भवः ब्रुवन्त्यामेव मार्तायाम् जनन्याम् भरताग्रजः। पादावासाद्य जग्राह वसिष्ठस्य च राघवः पुरोहितस्याग्निसमस्य तस्य वै बृहस्पतेरिन्द्र इवामराधिपः। प्रगृह्य पादौ सुसमृद्धतेजसः सहैव तेनोपविवेश राघवः। ततो जघन्यम् सहितैः स्वमन्त्रिभिः पुरप्रधानैश्च तथैव सैनिकैः जनेन धर्मज्ञतमेन धर्मवानुपोपविष्टो भरतस्तदाग्रजम्।
उपोपविष्टस्तु तदातिवीर्यवांस्तपस्विवेषेण समीक्ष्य राघवम् श्रियाज्वलन्तम् भरतः कृताञ्जलिर्यथा महेन्द्रः प्रयतः प्रजापतिम् किमेष वाक्यम् भरतोऽद्य राघवम् प्रणम्य सत्कृत्य च साधु वक्ष्यति इतीव तस्यार्यजनस्य तत्त्वतो बभूव कौतूहलमुत्तमम् तदा स राघवः सत्यधृतिश्च लक्ष्मणो महानुभावो भरतश्च धार्मिकः वृताः सुहृद्भिश्च विरेजिरेध्वरे यथा सदस्यैः सहितास्त्रयोग्मयः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 4अधिकशततमः सर्गः।